जय अधिकत्रिंशोऽध्यायः। गोप्यौचुः जयति तेऽधिकं जन्मना व्रजः श्रयत इन्दिरा शशदत्र हि दयितदृश्यतां दीक्षुतावका सुईधृतास्तव संविचिनुते शरदुदाशये जातु सातस शर्यसि योदर श्रीमुसादृशा शूरतनाथ ते शुल्कदाशिका वरदनिघ्नतो नेह किं वदः विषजणाप्यया व्याळराक्षसात् वर्षमारुतात् वैदुतानरात् वृषमयात्मजा विश्वतो भया दृशवते वयं रक्षितामो न खलु गोपिका नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मद्री विखनसार्थितो विश्वगुप्तये सखौदेवान् शाश्वताङ्कुरे विरचिता वयं वृष्णिधूर्यते चरणमीयुषां संश्रुतेर्भयात् करसरोरुहं कन्तकामदं शिरसि देहिनः श्रीकरग्रहं व्रजजनार्तिहन् वीरयोषितां जनस्म जन निजजनस्मया ध्वंसनस्मिता भज सखे भव किङ्करीस्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचे सुनः कृन्दिरीचयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमो यदि रधरशीधुना प्याययश्वनः तव कथामृतं तप्तजीवनं
कविविरीडितं कळेमशापं श्रवणमङ्गलं श्रीमदादतं भुवि गृह्णन्ति ते भूरिदा जनाः प्रहसितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृशः कुहकनो मनः ह्यो वयन्ति षडशि यद्व्रजा चारयन् पशून् नळिनसुन्दरं नाथ ते पदं शीलतृणाङ्कुरे सीदतीति नः कळिळतां मनः कान्तगच्छति दीनपरीक्षये नीलकुन्तले वनरुहाननं बिभ्रदावृतं धनरजस्वलं दर्शयन्मुहुर्मनसि न स्मरन् वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं सन्तमं च ते रमणस्तने शरीभयाधियन् सुरतवर्धनं शोकनाशनं श्वरितवेणुना सुश्रुचुम्बितम् इतरागविस्मारणनॄणां वितरवीरन स्तेदरामृतम् अटति यद्भवान् अन्निकाननं त्रुटियुगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पद्मकीदृशां पतिसुतान्वया भ्रातृवन्धवान् अतिविलङ्घ्यते त्यञ्च्युदागताः गतिविदस्तव गीतमोहितः गीतवयोषिता कस्त्वजेर्निशि रहसि संविदं ऋचयोदयं प्रहसिताननं प्रेमवीक्षणं बृहद्रुरः श्रियो वीक्ष्यध्यामते मुहुरति स्पृहा मुह्यते मनः।
व्रजबनौकशां व्यक्तिरङ्गदे वृजिनन्द्र्यळं भीषमङ्गलं त्यजमनाक्षना स्वस्पृहात्मनां सृजनहृदृजां यर्निषूदनं यत्ति सुजातचरणाम्बुरुहुंस्तनेशभीतासनैः प्रियदधीमहि कर्कशेषु तेनाटविमटसि तद्व्यथतेन किंस्वित् किर्पादिभिर्भ्रमति धीर्भवदायुषाङ्नः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नामेकोत्रिंशोऽध्यायः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। हरिः ॐ।